पूर्णमिदं पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। योगीन्द्राणां तुदङ्गेष्वधिकसुमधुरं मुक्तिपाजान्यवासो भक्तानां कामवश्य दुतिकुलसलयं नादा ते पादमूलं नित्यं चित्तस्थितं मे पवनपुरपदे कृष्ण कारुण्यसिन्धो ऋत्वा विशेषदाभा प्रतिशतु मुनि परमानन्द सन्तोषलक्ष्मी प्रतिशतु मुनि परमानन्द सन्तोषलक्ष्मी।